ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ತುಂಬ ಅಪರೂಪಕ್ಕೆ ಬರುವ ದಿನ. ಯಾಕಂದ್ರೆ ಇವತ್ತು 3ನೇ ಶ್ರಾವಣ ಶುಕ್ರವಾರ, ಚೌತಿ ಮತ್ತು ರೇವತಿ ನಕ್ಷತ್ರ ಒಟ್ಟಿಗೆ ಬಂದಿದೆ. ಮೊನ್ನೆ ಯಾರ್ಯಾರಿಗೆ ವರಮಹಾಲಕ್ಷ್ಮಿ ವ್ರತಾಚರಣೆ ಮಾಡ್ಲಿಕ್ಕಾಗ್ಲಿಲ್ವೋ ಅವರು ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿ, ಶುಭ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವುದರಿಂದ ಸಿಗುವ ಬೇರೆ ಫಲಗಳು ಹೀಗಿವೆ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಪರಮೈಶ್ವರ್ಯ ಅಂದರೆ ಅಷ್ಟೈಶ್ವರ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ವಿದ್ಯೆ ಮತ್ತು ಯಶಸ್ಸು ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ದಟ್ಟ ದರಿದ್ರತೆ ಇದ್ರೂ ಅದು ದೂರವಾಗ್ತದೆ. ಭೂವಿವಾದ ಬಗೆಹರಿಯುತ್ತದೆ. ಜೊತೆಗೆ ಕೀರ್ತಿ ಮತ್ತು ಪ್ರತಿಷ್ಠೆಯು ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಶ್ರಾವಣ ಮಾಸ ಶುಕ್ರವಾರ ಮತ್ತು ಚೌತಿ ಒಟ್ಟಿಗೆ ಬಂದ್ರೆ ಅದು ತುಂಬಾ ವಿಶೇಷ ಯೋಗ. ಯಾಕಂದ್ರೆ ಲಕ್ಷ್ಮೀ ತಾಯಿಯ ಜೊತೆ ಗಣೇಶ ದೇವರನ್ನು ಆರಾಧಿಸಿದ್ರೆ ಧನಾಗಮನದ ದಾರಿಯಲ್ಲಿ ಯಾವುದೇ ಅಡೆತಡೆಗಳು ಇರುವುದಿಲ್ಲ. ಈ ಸುವರ್ಣಾವಕಾಶವನ್ನು ಯಾರು ಕೂಡ ಬಿಡಬೇಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಗಣೇಶ ದೇವರು ವಾಸಿಸುವ ಲೋಕದ ಹೆಸರೇನು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸುಧಾ ವಿಭೂತಿ. ಸುಧಾ ಅವರೇ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ತಪ್ಪದೆ ಪೂರ್ತಿ 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಲಕ್ಷ್ಮೀ ತಾಯಿ ಯಾವ ಪುಷ್ಪದ ಮೇಲೆ ಕುಳಿತಿರುತ್ತಾರೆ? ಎ ಮಲ್ಲಿಗೆ, ಬಿ ಗುಲಾಬಿ, ಸಿ ಕಮಲ, ಡಿ ಸೇವಂತಿಗೆ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸರ್ವದೇವಕೃತ ಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಲಕ್ಷ್ಮೀ ಗಣೇಶಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ, ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ಪರಮೈಶ್ವರ್ಯಯುಕ್ತಂ ಚ ವಿದ್ಯಾವಂತಂ ಯಶಸ್ವಿನಂ ಭ್ರಷ್ಟರಾಜ್ಯೋ ಲಭೇದ್ರಾಜ್ಯಂ ಭ್ರಷ್ಟಶ್ರೀ ಲಭತೆ ಶ್ರಿಯಂ ಕೀರ್ತಿಹೀನೋ ಲಭೇತ್ ಕೀರ್ತಿಂ ಪ್ರತಿಷ್ಠಾಂ ಚ ಲಭೇತ್ ಧ್ರುವಂ. ಪರಮೈಶ್ವರ್ಯಯುಕ್ತಂ ಚ ವಿದ್ಯಾವಂತಂ ಯಶಸ್ವಿನಂ ಭ್ರಷ್ಟರಾಜ್ಯೋ ಲಭೇದ್ರಾಜ್ಯಂ ಭ್ರಷ್ಟಶ್ರೀ ಲಭತೆ ಶ್ರಿಯಂ ಕೀರ್ತಿಹೀನೋ ಲಭೇತ್ ಕೀರ್ತಿಂ ಪ್ರತಿಷ್ಠಾಂ ಚ ಲಭೇತ್ ಧ್ರುವಂ. ಪರಮೈಶ್ವರ್ಯಯುಕ್ತಂ ಚ ವಿದ್ಯಾವಂತಂ ಯಶಸ್ವಿನಂ ಭ್ರಷ್ಟರಾಜ್ಯೋ ಲಭೇದ್ರಾಜ್ಯಂ ಭ್ರಷ್ಟಶ್ರೀ ಲಭತೆ ಶ್ರಿಯಂ ಕೀರ್ತಿಹೀನೋ ಲಭೇತ್ ಕೀರ್ತಿಂ ಪ್ರತಿಷ್ಠಾಂ ಚ ಲಭೇತ್ ಧ್ರುವಂ. ಪರಮೈಶ್ವರ್ಯಯುಕ್ತಂ ಚ ವಿದ್ಯಾವಂತಂ ಯಶಸ್ವಿನಂ ಭ್ರಷ್ಟರಾಜ್ಯೋ ಲಭೇದ್ರಾಜ್ಯಂ ಭ್ರಷ್ಟಶ್ರೀ ಲಭತೆ ಶ್ರಿಯಂ ಕೀರ್ತಿಹೀನೋ ಲಭೇತ್ ಕೀರ್ತಿಂ ಪ್ರತಿಷ್ಠಾಂ ಚ ಲಭೇತ್ ಧ್ರುವಂ. ಪರಮೈಶ್ವರ್ಯಯುಕ್ತಂ ಚ ವಿದ್ಯಾವಂತಂ ಯಶಸ್ವಿನಂ ಭ್ರಷ್ಟರಾಜ್ಯೋ ಲಭೇದ್ರಾಜ್ಯಂ ಭ್ರಷ್ಟಶ್ರೀ ಲಭತೆ ಶ್ರಿಯಂ ಕೀರ್ತಿಹೀನೋ ಲಭೇತ್ ಕೀರ್ತಿಂ ಪ್ರತಿಷ್ಠಾಂ ಚ ಲಭೇತ್ ಧ್ರುವಂ. ಪರಮೈಶ್ವರ್ಯಯುಕ್ತಂ ಚ ವಿದ್ಯಾವಂತಂ ಯಶಸ್ವಿನಂ ಭ್ರಷ್ಟರಾಜ್ಯೋ ಲಭೇದ್ರಾಜ್ಯಂ ಭ್ರಷ್ಟಶ್ರೀ ಲಭತೆ ಶ್ರಿಯಂ ಕೀರ್ತಿಹೀನೋ ಲಭೇತ್ ಕೀರ್ತಿಂ ಪ್ರತಿಷ್ಠಾಂ ಚ ಲಭೇತ್ ಧ್ರುವಂ. ಪರಮೈಶ್ವರ್ಯಯುಕ್ತಂ ಚ ವಿದ್ಯಾವಂತಂ ಯಶಸ್ವಿನಂ ಭ್ರಷ್ಟರಾಜ್ಯೋ ಲಭೇದ್ರಾಜ್ಯಂ ಭ್ರಷ್ಟಶ್ರೀ ಲಭತೆ ಶ್ರಿಯಂ ಕೀರ್ತಿಹೀನೋ ಲಭೇತ್ ಕೀರ್ತಿಂ ಪ್ರತಿಷ್ಠಾಂ ಚ ಲಭೇತ್ ಧ್ರುವಂ. ಪರಮೈಶ್ವರ್ಯಯುಕ್ತಂ ಚ ವಿದ್ಯಾವಂತಂ ಯಶಸ್ವಿನಂ ಭ್ರಷ್ಟರಾಜ್ಯೋ ಲಭೇದ್ರಾಜ್ಯಂ ಭ್ರಷ್ಟಶ್ರೀ ಲಭತೆ ಶ್ರಿಯಂ ಕೀರ್ತಿಹೀನೋ ಲಭೇತ್ ಕೀರ್ತಿಂ ಪ್ರತಿಷ್ಠಾಂ ಚ ಲಭೇತ್ ಧ್ರುವಂ. ಪರಮೈಶ್ವರ್ಯಯುಕ್ತಂ ಚ ವಿದ್ಯಾವಂತಂ ಯಶಸ್ವಿನಂ ಭ್ರಷ್ಟರಾಜ್ಯೋ ಲಭೇದ್ರಾಜ್ಯಂ ಭ್ರಷ್ಟಶ್ರೀ ಲಭತೆ ಶ್ರಿಯಂ ಕೀರ್ತಿಹೀನೋ ಲಭೇತ್ ಕೀರ್ತಿಂ ಪ್ರತಿಷ್ಠಾಂ ಚ ಲಭೇತ್ ಧ್ರುವಂ. ಪರಮೈಶ್ವರ್ಯಯುಕ್ತಂ ಚ ವಿದ್ಯಾವಂತಂ ಯಶಸ್ವಿನಂ ಭ್ರಷ್ಟರಾಜ್ಯೋ ಲಭೇದ್ರಾಜ್ಯಂ ಭ್ರಷ್ಟಶ್ರೀ ಲಭತೆ ಶ್ರಿಯಂ ಕೀರ್ತಿಹೀನೋ ಲಭೇತ್ ಕೀರ್ತಿಂ ಪ್ರತಿಷ್ಠಾಂ ಚ ಲಭೇತ್ ಧ್ರುವಂ. ಪರಮೈಶ್ವರ್ಯಯುಕ್ತಂ ಚ ವಿದ್ಯಾವಂತಂ ಯಶಸ್ವಿನಂ
भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं
कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्
परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं
भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं
कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद् राज्यं भ्रष्टश्रीर्लभते श्रियम् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्
परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराजो लभेद्राजं भ्रष्टश्रीर्लभते श्रियं कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्